नमस्ते मित्राणि, शुभसन्ध्या। तो सम्प्रति वयं संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतशिक्षणपद्धतिसम्पर्कीय कांश्चन प्रश्नान् आलोचनां कुर्मः। कदाचित् एतद् प्रश्नपत्रं सम्पूर्णरूपेण अस्माकं प्लेलिस्ट् मध्ये स्यात्, यतोहि गतवर्षे अपि परीक्षायाः पूर्वमेव एतत् प्रश्नपत्रं वयम् अभ्यासं कृतवन्तः। एतस्मात् प्रश्नपत्रात् एव बहवः प्रश्नाः अपि परीक्षायामपि आसन् एव। तर्हि आरम्भं कुर्मः। गत रविवासरे वयं मोक् टेस्ट् कृतवन्तः, तस्य सम्पूर्णसूचना छात्राणां सूची अनुगुणं समूहे प्रेषितवान्, भवन्तः द्रष्टुम् अर्हन्ति। यदि एतावत्पर्यन्तं प्रथम मोक् टेस्ट् मध्ये भागं न गृहीतवन्तः, इदानीमेव ग्रहणं कुर्वन्तु। आगामि मोक् टेस्ट् आगामि रविवासरे आगमिष्यति, तावत्पर्यन्तं भवन्तः टेलिग्राम् मध्ये प्रविशन्तु सूचना इत्यादिकं प्राप्तुम्। एतावत्पर्यन्तं यदि सब्स्क्रैब् इत्यादिकं न कृतवन्तः तर्हि सब्स्क्रैब् इत्यादिकम् आरम्भं कुर्मः। प्रथमप्रश्नः भवति कौशलसम्पर्के एव। पठनकौशलस्य विधिः वर्तते। पठनकौशलस्य एतेषु विधिषु का एका विधिः भवति? अक्षरविधिः, शैक्षिकभ्रमणविधिः, कथनविधिः, अभिव्यक्तिविधिः। पश्यामः चेत् तत्र समीचीनम् उत्तरम् अस्माकं भवति अक्षरविधिः इति। पठनकौशलं यदा वयं नाम छात्रस्य पठनकौशलस्य विकासं कुर्मः, प्रारम्भिकसमये किं भवति? वर्णज्ञानं भवति। वर्ण एव अक्षरं तत्र आगच्छति, अक्षरं अनन्तरं शब्दः, अनन्तरम् आगच्छति वाक्यः। यदा वयमपि पठितवन्तः प्रारम्भिकसमये किं भवति? लघुवर्णतः अस्माकं पठनस्य प्रारम्भः भवति। यथा अ इति वर्णतः प्रारम्भिके वयं पठितवन्तः। अ इति शब्दात्, अ इति वर्णात् परं वयं किं पठितवन्तः? अ इति पदं व्यवहारं कृत्वा अरट इति शब्दं पठितवन्तः। परवर्तसमये एकं वाक्यं पठितवन्तः। अतः पठनकौशलस्य एका यदि का विधिः अस्ति, सा विधिः भवति अक्षरविधिः इति। भ्रमणविधिद्वारा पठनकार्यं न भवति। कथनविधिः किं भवति? एकम् अभिव्यक्तिविधिः भवति। भाषणकौशलस्य विधिः भवितुम् अर्हति, किन्तु पठनकौशलस्य कथनविधिः न भवति एव। अभिव्यक्ति तदेव अस्ति, किमस्ति? स्वकीयभावमेव प्रकाशनं वयं कुर्मः अभिव्यक्तिविधिद्वारा। अतः अत्र सम्यक् विकल्पः किं भवति? अक्षरविधिः इति। अक्षरविधिद्वारा एव किं भवति? पठनकौशलं प्रारम्भः भवति। एतत् स्मरणे स्थापनीयं। पठनं पुनश्च लेखनम् उभयोः कार्यं कथं भवति? प्रारम्भिकसमये अक्षरतः आरम्भः भवति। अक्षर इत्युक्ते वर्णतः। प्रारम्भिकसमये वर्णज्ञानः एकं स्थापयामि। वर्णज्ञानः, वर्णात् परं शब्दः। सम्पूर्णलेखने कदाचित् नाम स्क्रीन् मध्ये नाम तावत् स्थानं न भवति। परवर्तिसमये शब्दज्ञानः, प्रारम्भे वर्ण, परवर्तिसमये शब्द, कुत्रचित् पदम् इत्यपि भवति, तत्रापि संशयः न करणीयः। अनन्तरम् आगच्छति वाक्य इति। परवर्तिसमये अनुच्छेदमपि प्रतिगन्तुमपि अर्हति एव। वर्णशब्दवाक्य अनुच्छेद एवं प्रकारेण पठनकौशलस्य चतस्र तत्र सोपानानि भवन्ति। यदि छात्रं वयं पाठयामः तत्र काचित् एषा एका विधिः भवति एव। अस्तु, अग्रे गच्छामः। परवर्ती प्रश्नः अस्ति प्रस्तावना विषयस्य उपस्थापनं, तुलना, सामान्यीकरणम्। क्षम्यतां, नॉइस् क्लियर् नास्ति इति इदानीमेव अहं तत्र दृष्टवान् एव। तत्र सेट्टिङ्ग् मध्ये काचित् समस्या आसीत्। अस्तु, इदानीम् आरम्भं कुर्मः। द्वितीयप्रश्नं पश्यामः। प्रस्तावना विषयोपस्थापनं, तुलना, सामान्यीकरणं, प्रयोगः, एषा पञ्चपदी केन प्रस्तुता? पश्यन्तु, पञ्चपदीनां सम्पर्के एकः प्रश्नः तु प्रायः आगच्छति परीक्षासु एव। अतः पञ्चपद्धतिः के सन्ति एतत् स्मरणे स्थापयन्तु। प्रस्तावना इति कौशलमेकं भवति। प्रारम्भिकसमये आगच्छति, परवर्तिसमये अस्ति उपस्थापना, स विषयस्य उपस्थापना, तुलना, अनन्तरं सामान्यीकरणं, परवर्तिसमये प्रयोगः। प्रयोगः इत्युक्ते अत्र प्रयोगमूल्याङ्कनमेव भवति एव। अतः अत्र वदति एते पञ्चपद्धतिः केन निर्मिता इति। वीपी वकील् महोदय, हर्वाटिन्न महोदय, वाल्टिन् महोदय, न केनापि। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? पञ्चपद्धतिः एतस्य यदि कश्चन भवति चेत् स भवति एव हर्वटीय महोदय। हर्वटीय महोदय एव किं करोति? पञ्चपद्धतिः इत्युक्ते शिक्षणक्षेत्रे पञ्चपद्धतीनामेव आरम्भं करोति। ते च भवन्ति प्रस्तावना, विषय उपस्थापनं, तुलना, सामान्यीकरणं, प्रयोगः। अनन्तरं भारतवर्षे किं भवति? यदा प्रत्यक्षपद्धत्या प्रारम्भः भवति, तस्मिन् समये पञ्चपद्धतीनां किञ्चित् सरलीकरणं कृत्वा अत्र भिन्नरूपेण स्थापयन्ति। इत्युक्ते यदा वयं पश्यामः, यदि साक्षात् कुत्रचित् गत्वा पाठयामः, तत्र पञ्चपद्धतीनां प्रयोगं कृत्वा कदापि पाठयितुं न शक्नुमः। किमर्थम् इत्युक्ते तत्र समयेन एव विषयस्य समाप्तिः न भवति। अतः तेषु स्थानेषु किं भवति? नाम केचन अन्ये भाषामनोवैज्ञानिकः, शिक्षणसंस्थाभिः अपि पञ्चपद्धतिस्थाने त्रयाणां प्रयोगं कुर्वन्ति। किं वदन्ति ते? प्रस्तुति, उपस्थापना, तुलना, पुनश्च सामान्यीकरणं, प्रयोगः। एतेषां स्थाने ते किं कृतवन्तः? प्रारम्भिकसमये उपक्रमः, परवर्तिसमये अस्ति उपस्थापना, उपस्थापनमध्ये किं भवति? उपस्थापनमध्ये तुलना, सामान्यीकरणे सर्वे एव आगच्छन्ति एव। अनन्तरं भवति किं? प्रयोगः। प्रयोगः इत्युक्ते एतद् भवति मूल्याङ्कनम् इति। एवं प्रकारेण त्रिषु भागेषु अनन्तरमेव एतद् विभाजनं भवति एव।
परवर्ती समये केचन अपि एतस्य नामकरणमपि कृतवन्तः किं मनोविज्ञानपद्धति इति अपि भिन्न नाम अस्ति एव, त्यजामः एव। अस्तु, हर्वटीय महोदयेन एव प्रस्तावना विषय उपस्थापना तुलना इत्यादि विषये एव स्वस्य मतं दत्तवान् एव। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। तृतीय प्रश्नः अस्ति, यस्मिन् काव्यविधे शिक्षकः पूर्वं शब्दानां व्याख्यां करोति, ततः परं श्लोकस्य अर्थं कथयति, स विधि केन नाम्ना कथितः? अर्थात् प्रारम्भिकसमये शिक्षकः किं करोति, शब्दानां व्याख्यां करोति, एका पङ्क्तिः अस्ति, पङ्क्तेः अर्थं स वदति एव प्रारम्भिकसमये। परवर्ती समये किं करोति, श्लोकस्य अर्थं कथयति। परवर्ती समये श्लोकस्य अर्थम् एकस्य शब्दस्य प्रारम्भिकसमये व्याख्यां करोति, परवर्ती समये श्लोकस्य किं करोति, अर्थं वदति एव। एषा विधि केन नाम्ना कथिता? दण्डान्वय, खण्डान्वय, व्याख्याविधि, गीतविधि। पश्यामः चेत् अत्र समीचीनविकल्पः किं भवति, दण्डरूपेण स साक्षात् अर्थरूपेण वदति, अतः एषा पद्धतिः भवति, एषा विधिः भवति पद्यशिक्षणस्य दण्डान्वय विधिः इति। पद्यशिक्षणक्षेत्रे एव पद्धतिद्वयं प्रचलति। मूलतः तु अन्वयपद्धतिः इति भवति। अन्वयपद्धतिः एव पुनश्च भागद्वयं भवति, एकं भवति दण्डान्वय, परवर्ती समये भवति खण्डान्वय इति। अतः वक्तुं शक्नुमः वयम् अत्र किमेव, दण्डान्वय पद्धतिद्वारा अत्र शिक्षकः किं करोति, प्रारम्भिकसमये श्लोकस्य अर्थं वदति, परवर्ती समये तस्य व्याख्यां करोति इत्यादि इत्यादि एव। अतः सम्यक् विकल्पः अत्र दण्डान्वय विधिः इति भवति। परवर्ती प्रश्नः अस्ति, चतुर्थ प्रश्नः, आचार्य भरतानुसारं नाटकमञ्चनस्य शिक्षणस्य प्रमुख उद्देश्यम् अस्ति। वयं जानीमः एव, नाट्यशास्त्रस्य रचनाकारः भवति भरतमुनिः एव। क्षम्यतां, भरतस्य नाटकमञ्चनस्य शिक्षणस्य प्रमुख उद्देश्यं किम्? अत्र प्रश्नं करोति, नाट्यशिक्षादानस्य प्रमुख उद्देश्यं किम् अस्ति इति। वयं नाटकं किमर्थं प्रदर्शनं कुर्मः, नाटकशिक्षणं छात्रेभ्यः किमर्थं दद्मः इत्युक्ते, तेन छात्राः विनोदं प्राप्नुवन्ति, विनोदम् इत्युक्ते आनन्दं प्राप्नुवन्ति, हितोपदेशमपि ते प्राप्नुवन्ति, विश्रान्तिमपि प्राप्नुवन्ति। अतः अत्र सम्यक् विकल्पः भवति एतानि सर्वाणि इति। आचार्य भरतानुसारं नाटकमञ्चनशिक्षणस्य प्रमुखम् उद्देश्यम् अस्ति विनोदजननं, हितोपदेशजननं, विश्रान्ति, एते सर्वे एव भवन्ति अस्माकं नाटकशिक्षणस्य एव उद्देश्यानि एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु, व्याकरण अनुवादविधिः यस्मिन् विधिः स्थूलात् सूक्ष्मं, सरलात् कठिनं, ज्ञातात् अज्ञातं प्रति, मनोविज्ञानात् विज्ञानं प्रति इत्यादीनां वैज्ञानिकनियमानां परिपालनं भवति, एषा विधिः केन नाम्ना प्रसिद्धा? सामान्यरूपेण पश्यामः चेत् प्रश्नः तु विशालः अस्ति, किन्तु उत्तरम् अत्यन्तं सरलं भवति एव। व्याकरण अनुवादविधेः अन्य नाम किम् अस्ति? व्याकरणविधेः अन्य नाम किम् अस्ति? भण्डारकरविधिः इति। यतो हि एतस्याः विधेः प्रयोगो भारतवर्षे कः करोति? भण्डारकर महोदय। तस्य पूर्णनाम अस्ति डॉक्टर गोपालकृष्ण भण्डारकरः। यदा मेकाल् शिक्षा भारतवर्षं प्रति आगच्छति, तस्मिन् समये एव भण्डारकर महोदय किं करोति? अनुवादविधि अर्थात् व्याकरण अनुवादविधिमेव भारतीयशिक्षाक्षेत्रे प्रयोगं कर्तुम् इच्छति एव। अतः सः इच्छति, अतः तस्य नाम्ना एव विधिः प्रचलति। अतः अत्र सम्यक् विकल्पः भवति भण्डारकरविधिः इति। अन्ये ये विकल्पाः सन्ति, निर्वातविधिः, सरला विधिः, व्याख्यानविधिः, इति सर्वे अशुद्धं भवति। सम्यक् विकल्पः भण्डारकरविधिः इति एव भवति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु, यदि शिक्षकः शिक्षणेन सह संवेगात्मक उष्णताम् अपि प्रतिपादयति, तदा तस्य शिक्षणं किं भवति? यदा शिक्षकः किं करोति? शिक्षणेन सह यदा सः पाठयति, तस्मिन् समये सः किं करोति? संवेगात्मकम् उष्णताम् अपि सामान्यरूपेण ददाति। छात्रः किं करोति? उत्साह प्रदानं करोति। तदा तस्य शिक्षणं किं भवति? मन्दं भवति, त्वरितं भवति, सामान्यं भवति, प्रभावी भवति। यथा भवन्तः पश्यन्तु, भवन्तः छात्रान् पाठयन्ति, पाठनसमये एव लघुकथाम् एव श्रावयन्ति, तेन तस्य शिक्षणं किं भवति भवतां? प्रभावी भवति एव। तत् सम्यक् विकल्पः अत्र भवति, शिक्षा प्रभावीजनकं भवति इति। तथा भवन्तः अपि अग्रे अपि गत्वा अपि शिक्षादानक्षेत्रे कर्तुम् अर्हन्ति। यदा कदापि भवन्तः पाठयन्ति, पाठनसमये किञ्चित् यदि छात्राणां कृते उत्साहजनकं वाक्यं वदन्ति, तर्हि तेन छात्राः स्वयमेव किं प्रभाविताः भवन्ति एव। परवर्ती प्रश्नः अस्ति, भाषणकौशलस्य सम्पादनाय साधनं विद्यते। भाषणकौशलं सम्पादयितुम् एतेषु किम् अस्ति? तस्य साधनमेकं कथाश्रवणं, पदक्रीडा, पठनं, क्षम्यताम्, अभ्यासः, पठनं। भाषणकौशलं सम्पादयितुम् एतेषु भवतः साधनं किं भवति? अत्यन्तं नाम उत्तमः प्रश्नः अस्ति। कौशलसम्पर्कात् एव प्रश्नः भवति। पद्यशिक्षणस्य कस्मिन् विधे प्रश्नाः व्याकरणसम्बन्धिताः भवन्ति? क्षम्यताम्, अत्र सामान्य टेक्निकल् समस्या भवति, अतः मध्ये मध्ये कौट् भवति एव। पद्यशिक्षणस्य कस्मिन् विधे प्रश्नाः व्याकरणसम्बन्धिताः भवन्ति? खण्डान्वयविधे, दण्डान्वयविधे, भाषाविधे, तुलनाविधे। सामान्य प्रश्नः अस्ति एव। व्याकरणाधारितः प्रश्नः कस्यां
पद्धत्यामेव भवन्ति। इत्युक्ते यदा वयं पद्यशिक्षणं दद्मः तस्मिन् समये कस्यां पद्धत्यां किं भवति, ये प्रश्नाः आगच्छति ते प्रश्नाः व्याकरणसम्बन्धिताः भवन्ति। खण्डान्वये दण्डान्वये भाष्यविधे तुलनाविधे। समीचीनम् उत्तरम् अत्र किं भवति, भवन्तः वक्तुं शक्नुवन्ति एव। अत्र किं शुद्धम् उत्तरं भवेत् एव। भाष्यविधे तु नास्ति, तुलनाविधे नास्ति। अत्र खण्डान्वये अथवा दण्डान्वये एतेषु एव एतयोः मध्ये एकः विकल्पः शुद्धं भवेत् एव। यदि वयं पश्यामः चेत् अत्र पद्यशिक्षणे यदि वयं व्याकरणज्ञानं यदि छात्रेभ्यः दातुम् इच्छामः तदर्थं किं भवति, एका एव पद्धतिः सा भवति दण्डान्वयविधिः। दण्डान्वयविधिद्वारा वयं किं कुर्मः, तत्र छात्राणां कृते व्याकरणज्ञानं सामान्यरूपेण दातुं शक्नुमः एव। अतः भवन्तः एतद् अस्माकं यद् भवति उत्कलसर्वकारपक्षतः प्रकाशितं भवति संस्कृतशिक्षणशिक्षादान पद्धतिः, तत्र पृष्ठसङ्ख्या 145 इति द्रष्टुमर्हन्ति। तत्र एतस्मिन् विषये स्पष्टरूपेण उल्लिखितः अस्ति। किमर्थम् इत्युक्ते बहवः एतस्मिन् विषये चर्चामपि कृतवन्तः। खण्डान्वयविधिः अस्ति, नैकेषु स्थानेषु लिखितमपि भवति, किन्तु एतस्य सम्यक् रूपेण भवन्ति यदि द्रष्टुम् इच्छन्ति, प्रमाणरूपेण यदि प्राप्तुम् इच्छन्ति, तत्र स्पष्टरूपेण उल्लिखितः अस्ति एव। अनया पद्धतिद्वारा किं भवति, छात्रः सन्धि समास प्रत्यय प्रकृति विषये उत्तमज्ञानं प्राप्तं भवति इति। अतः पद्यशिक्षणे किं भवति, यदि वयं छात्राणां कृते व्याकरणज्ञानं दातुम् इच्छामः तदर्थं किं भवति, दण्डान्वयपद्धतिः एव उत्तमा पद्धतिः भवति एव। केचन वदन्तः सन्ति एव सप्तमप्रश्नस्य उत्तरं किं भवेत् इति। अत्र सामान्य टेक्निकल् समस्या अस्ति, अतः एव मध्ये मध्ये कट् भवति एव। भाषणकौशलसम्पादने साधनं भवति। यदि भाषणकौशलस्य यदि साधनम् एतेषु किं भवति, तत्र सम्यक् विकल्पः भवति अभ्यासः इति। एतत् पश्यन्तु, अभ्यासः इति तस्य किं भवति, एकं माध्यमं भवति। तत्र भाषणकौशलस्य विकासार्थं किं भवति, तत्र सोपानत्रयं भवति। एकम् अस्ति उच्चारणशिक्षणं, सम्भाषणाभ्यासः, भाषणदक्षता। अतः अत्र सम्यक् विकल्पः किं भवति, भाषणकौशलस्य सम्पादने एतेषु साधनं किं भवति, अभ्यासः। यावत् सः अभ्यासं करोति, यावत् सः वक्तुम् इच्छति, तावदेव तस्य भाषणं तथैव शुद्धं भवति। अतः सम्यक् विकल्पः अत्र भवति अभ्यासः इति। अतः एतत् भवन्तः सर्वे स्मरणे स्थापयन्तु एव। वास्तविकरूपेण एतस्य भवन्तः किं तत्र प्रमाणरूपेण अपि द्रष्टुमर्हन्ति। संस्कृतशिक्षादानपद्धतिः यद् अस्ति तत्र पृष्ठसङ्ख्या 120 पुनश्च 121 मध्ये तत् स्पष्टरूपेण उल्लिखितः अस्ति। भाषणकौशलसम्पादनार्थं साधनं किं भवति, अभ्यासः एव भवति। अग्रे पश्यामः, नवमं प्रश्नं प्रति गच्छामः। सामाजिकदृष्टिकोण शिक्षायाः मुख्यम् उद्देश्यं, तत्र मुखम् इति प्रमुखम् उद्देश्यं वर्तते। सामाजिकदृष्टि अनुगुणं शिक्षायाः प्रमुखम् उद्देश्यं किम् अस्ति, धनार्जनम्। इदानीं तु तदेव अस्ति, व्यावसायिकशिक्षाप्रदानं, धनं नाम शिक्षां ग्रहणं कृत्वा पुनश्च धनं स्वीकृत्य एव शिक्षां प्रयच्छन्ति। अतः व्यवसायीकरणम् अथवा अवकाशस्य सदुपयोगं वयं किमर्थं पाठयामः इत्युक्ते यत्र अवकाशः आगच्छति तदर्थमेव तस्य सदुपयोगं कुर्मः, तदर्थं पाठयामः न मानवजीवनस्य सर्वाङ्गीणविकासः। अत्र सम्यक् विकल्पः भवति, मानवजीवनस्य सर्वाङ्गीणविकासार्थं वयमेव शिक्षां दद्मः एव। अतः अत्र सम्यक् विकल्पः भवति, चतुर्थविकल्पः एव मानवजीवनस्य सर्वाङ्गीणविकासार्थमेव। तत्र किं भवति, अस्माकं मानवजीवनस्य सर्वाङ्गीणविकासार्थं वयं शिक्षामेव दद्मः एव। तदेव अस्माकं प्रमुखम् उद्देश्यं भवति एव। बहूनां मतम् अस्ति तत्र मोक् टेस्ट् मध्ये धनं भवतु इति, दूरवाणीं कृत्वा बहवः उक्तवन्तः, किन्तु पुनश्च अत्र स्पष्टतां करोमि, मोक् टेस्ट् निमित्तं वयं 1 रूप्यकाणि अपि न नयामः। एतत् सम्पूर्णं फ्री अस्ति एव। अग्रे पश्यामः, कण्ठस्था तु या विद्या कस्य शिक्षणपद्धत्याः मूलस्रोतः अस्ति। कण्ठस्थीकरणम् अत्र पद्धतयः सन्ति, शीघ्रं समापयामः। कण्ठस्थीकरण या पद्धतिः अस्ति, सा पद्धतिः कस्याः पद्धत्याः मुख्यं नाम अंशः अस्ति। कण्ठस्थीकरणं वयं कस्यां पद्धत्यां कुर्मः, पाठ्यपुस्तकपद्धतिः, प्रत्यक्षपद्धतिः, पाठशालापद्धतिः, समन्वयपद्धतिः। अस्माकं कण्ठस्थीकरणं यदि पश्यामः चेत् इदानीमपि पाठशालापद्धतिः अस्ति तत्रैव अधिकाधिकं दृश्यते। इत्युक्ते पाठशाला मध्ये गुरुकुलेषु किम् आसीत्, तत्र सम्पूर्णविषयस्य रटनं करोतु, एतदेव अस्माकं तत्र लक्ष्यमासीत्। प्रत्यक्षपद्धतिः तु साक्षात् मनोविज्ञानिकी अस्ति, अतः एतत् न भवति। पाठशालापद्धत्यामेव कण्ठस्थीकरणमेव तत्र मुख्यं लक्ष्यमासीत्। परवर्ती प्रश्नः अस्ति, अधुक्तः विधयः काठिन्यनिवारणविधयः इति नाम्ना प्रसिद्धः। एतेषु काठिन्यनिवारणनिमित्तं का पद्धतिः प्रचलति इति। उद्बोधनविधि, प्रवचनविधि, स्पष्टीकरणविधि, एते त्रयः। अत्र पश्यन्ति चेत् अत्र समीचीनविकल्पः किं भवति, एते त्रयः एव भवन्ति किं नाम काठिन्यनिवारणनिमित्तम् एव सहायतां कुर्वन्ति। यदि काठिन्यनिवारणं यदि कर्तुम् इच्छन्ति शिक्षादानक्षेत्रे, तत्र भवन्तः उद्बोधनं दत्वापि छात्रस्य संशयस्य निवारणं कर्तुम् अर्हन्ति, प्रवचनरूपेण उक्त्वापि तस्य संशयस्य निवारणं कर्तुम् अर्हन्ति, पुनश्च स्पष्टीकरणं कृत्वापि कर्तुम् अर्हन्ति। अतः सम्यक् विकल्पः अत्र किं भवति, एते त्रयः इति। एते त्रयः एव भवन्तः संशयस्य निवारणं कर्तुम् अर्हन्ति एव। अतः सम्यक् विकल्पः भवति एते त्रयः इति। परवर्ती प्रश्नं प्रति गच्छामः।
उच्चारणशिक्षणे अनुवाचनं प्रश्नोत्तरं काठिन्य निवारणं च सोपानावसरे शिक्षकेण का विधे अनुसरणीयः। शिक्षकः अस्ति स किं कर्तुम् इच्छति, उच्चारण शिक्षणं कर्तुम् इच्छति। उच्चारणशिक्षणे अतः तत्र सम्यक् विकल्प तृतीयविकल्पे भवति। परवर्ती प्रश्नः अस्ति पाठ्यपुस्तकस्य प्रारम्भाय छात्राणां पूर्वज्ञानस्य आधारितः प्रश्नाः कथ्यन्ते। तत्र छात्राणां किं भवति, तत्र पाठ्यपुस्तकस्य यदा आरम्भः भवति तस्मिन् समये छात्राणां पूर्वज्ञानस्य आधारित ये प्रश्नाः भवन्ति, ते प्रश्न कीदृशाः प्रश्नाः भवन्ति, प्रस्तावना, आवृत्त्यात्मक, निदानात्मक, बोधात्मक। यदा वयं प्रश्नानां सम्पर्के आगच्छति, कदाचित् प्रश्नः अपि आगच्छति, यदा शिक्षकः कक्षायां कतिविधप्रश्नाः पृच्छति, तत्र भवन्तः वक्तुम् अर्हन्ति चतुर्विधप्रश्नाः पृच्छति इति। प्रारम्भिकसमये प्रस्तावनात्मकप्रश्नः भवति, परवर्ती समये बोधात्मकप्रश्नः आगच्छति, तत्र आवृत्त्यात्मकप्रश्नाः भवन्ति, अन्तिमे निदानात्मकप्रश्नाः भवन्ति। अतः तादृशः तु प्रश्नः कदाचित् न आगच्छति एव, कतिविधप्रश्नाः सन्ति इति। अत्र प्रश्नः किमस्ति एकवारं पश्यन्तु। पाठ्यपुस्तकस्य प्रारम्भिकसमये इत्युक्ते एकं विषयं शिक्षकः पाठयितुं गच्छति तस्य पूर्वमेव छात्राणां पूर्वज्ञान आधारितप्रश्नाः सः वदति एव, तद् किमुच्यते इति। अत्र सम्यक् विकल्पः किं भवति, प्रस्तावनात्मकप्रश्नः इति। इत्युक्ते तत्र शिक्षकः ये प्रश्नाः पृच्छति ते प्रश्नाः प्रस्तावनात्मकप्रश्नाः भवन्ति। यथा भवन्तः पश्यन्तु, चिन्तयामि ये खलु B.Ed कृतवन्तः एव, शिक्षाशास्त्री मध्ये पठितवन्तः, तेषाम् एतस्मिन् विषये सम्यक् ज्ञानं स्यात् इति। यतोहि तत्र एतादृशाः प्रश्नाः पृच्छन्ति प्रायतः। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। भाषाशिक्षणकौशलेषु अन्तिमं कौशलम् अस्ति। अत्यन्तः सरलः प्रश्नः अस्ति एव, अयं प्रश्नः अपि परीक्षायाम् आसीत् अपि। भाषाशिक्षणकौशलेषु अन्तिमं कौशलम् अस्ति अथवा सर्वाधिककठिना। प्रारम्भिकसमये श्रवणं चलति, अतः श्रवणम् अत्र न भवति, अर्थात् भाषाशिक्षणक्षेत्रे प्रथमं कौशलं किं भवति चेत् तत्र प्रथमं कौशलं भवति एव श्रवणम् इति। परवर्ती समये आगच्छति भाषणस्य अंशः। श्रवणात् परं वयं भाषणं कुर्मः, भाषणस्य ज्ञानं प्राप्नुमः, अतः द्वितीयविकल्पः भाषणं भवति। परवर्ती समये पठनं कुर्मः, अन्तिमे एव लेखनं भवति, अतः भाषाकौशलेषु अन्तिमं कौशलम् अस्ति लेखनम् इति। अत्र शुद्धम् उत्तरं किं भवति, लेखनम् इति एव अत्र शुद्धम् उत्तरं भवति एव। भाषाशिक्षणकौशलेषु अन्तिमं कौशलं भवति लेखनम् इति। परवर्ती प्रश्नः अस्ति व्याकरणशिक्षणविधिषु एषा विधिः न परिगण्यते। यदा वयं व्याकरणं पाठयामः तस्मिन् समये एतस्य पद्धत्याः प्रयोगं न कुर्मः इति पश्यामः चेत् अत्र सम्यक् विकल्पः किम् अस्ति, अभिनयविधिः इति। अभिनयविधिद्वारा किं भवति, नाटकप्रस्तुतिः भवति, न तु व्याकरणज्ञानं। व्याकरणपाठनार्थम् इत्युक्ते आगमनपद्धतिः चलति, निगमनपद्धतिः चलति। आगमनपद्धतेः अन्य नाम अस्ति आरोहपद्धतिः इति। अतः सम्यक् विकल्पः अत्र किम् अस्ति, अभिनयविधिः इति। अभिनयविधिद्वारा व्याकरणशिक्षणं न भवति। व्याकरणशिक्षणार्थं यद्यपि बहव्यः पद्धतयः सन्ति, तथापि समग्र भारते अर्थात् अधिकाधिकस्थानेषु एव आगमनविधिः अथवा निगमनविधेः एव प्रयोगः भवति एव। एतयोः एव अन्य नाम भवति आरोहपद्धतिः, अवरोहपद्धतिः इति। अस्तु, अग्रे गच्छामः परवर्ती विकल्पं प्रति। अध्यापकेन काव्यमयं वातावरणं कस्य पाठ्ययोजनायाम्, अत्र सामान्यरूपेण प्रश्नः अस्ति काव्यमय वातावरणं कस्य पाठ्ययोजनायां भवति इति। व्याकरणपाठ्ययोजनायां तु न भविष्यति, अतः अयं विकल्पः शुद्धं भवति एव। व्याकरणपाठ्ययोजनायां वयं काव्यं न वदामः, नाटकपाठ्ययोजनायामपि काव्यमय वातावरणं न भविष्यति, गद्यपाठ्ययोजनायामपि न भविष्यति। अतः सम्यक् किं विकल्पः भवति, पद्यपाठ्ययोजनायां। पद्यपाठ्ययोजना यत्र चलति तस्मिन् स्थाने एव किं भवति, तत्र काव्यमय वातावरणम् एव भवति एव। परवर्ती अस्ति विचारसम्प्रेषणस्य प्रभावी माध्यमम् अस्ति। अस्माकं मनसि यः विचारः अस्ति तं विचारं वयं वास्तविकरूपेण अन्यत्र प्रकटयितुम् इच्छामः, अतः तस्मिन् समये वयम् अस्माकं माध्यमः कः स्यात्, अभिव्यक्ति शैली कौशलं भाषा। पश्यामः चेत् प्रायः सर्वे विकल्पाः एव समीचीनाः इति प्रतिभाति, किन्तु तेषु चतुर्षु विकल्पेषु सम्यक् विकल्पः अत्र कः भवति इत्युक्ते भाषा इति भवति। भाषाद्वारा वयं किं कुर्मः, अस्माकं विचारस्य सम्प्रेषणं कर्तुं सम्यक् रूपेण शक्नुमः एव। अतः अत्र सम्यक् विकल्पः किं भवति, भाषा इति। भाषाद्वारा एव अस्माकं विचारस्य, अस्माकं चिन्तनम् अभिव्यक्तिं कुर्मः, तत्र उत्तमशैलीः अपि प्रयोगं कुर्मः, पुनश्च यस्य सद्विधे उत्तमकौशलमस्ति भाषणस्य, सत् उत्तमरूपेण तस्य भाषणमेव परिव्यक्तं कर्तुम् अर्हति। अतः सम्यक् विकल्पः अत्र अस्ति भाषा इति। परवर्ती प्रश्नः अस्ति सामान्यतः अनुवादस्य कति भेदाः सन्ति। एतत् किञ्चित् स्मरन्तु एव, बहूनाम् अत्र संशयः भवति, केचन 4 वदन्ति, केचन 2 इति वदन्ति, अतः एतत् सम्यक् रूपेण अवगच्छन्तु एव। सामान्यतः अनुवादस्य कति भेदाः भवन्ति, 4, 3, 5, 7।
अत्र समीचीनम् उत्तरं किं स्यात् एतत् भवन्तः अपि तत्र वदन्तु अपि। अनुवादस्य मुख्यतः किं भवति, तत्र भेदद्वयं भवति। एकं भवति अत्र विकल्प वास्तविकरूपेण नास्ति, अनुवादस्य भेदद्वयं भवति। एकं भवति आख्यरिक अनुवादः, अनन्तरं भवति अनुकृति इति। आख्यरिक अनुवादः पुनश्च भवति अनुकृति इति। अत्रापि केषुचित् स्थानेषु एवमपि उल्लिखितः भवति आख्यरिक अनुवादः छायानुवादः इति। पुनश्च अत्रापि संशयः गच्छति केषुचित् स्थानेषु चत्वारि लिखितमस्ति, अतः सम्यक् विकल्पः किं स्यात् इति। अतः तेषु स्थानेषु किं करणीयं, प्रारम्भिके प्रश्नं सम्यक् रूपेण द्रष्टव्यमेव। यथा अत्र चत्वारि इति लिखितमेव, द्वयम् इति कुत्रापि लिखितं नास्ति। भवन्तः अपि पुस्तकमपि द्रष्टुम् अर्हन्ति, संस्कृतभाषाशिक्षणशिक्षादानपद्धतिः, तत्र पृष्ठसङ्ख्या 100 इति अस्ति। तत्र स्पष्टरूपेण उल्लिखितमस्ति यत् अनुवादः मुख्यतः द्विविधः इति। एकम् अस्ति आक्षरिक अनुवादः, अनन्तरम् अस्ति अनुकृति इति। तदेव उच्यते केषुचित् स्थानेषु आक्षरिक अनुवादः छायानुवादः इति। तथापि केचन वदन्ति एतत्तु चतुर्षु भागेषु व्यक्तः अस्ति इति। ते अत्र संशयः स्वयमेव आगच्छति, तर्हि तत्र सम्यक् विकल्पः किं भवेत् इति। तत्र भण्डारकरस्य मतानुसारं किं भवति, व्याकरण अनुवादक्षेत्रे अनुवाद पद्धति चतुर्षु भागेषु व्यक्तः भवति। एकं व्याकरणाधारितपाठः, पुनश्च अभ्यासः, पुनश्च संस्कृतात् मातृभाषां प्रति अनुवादः, पुनश्च मातृभाषातः संस्कृतं प्रति अनुवादः। एवं प्रकारेण तस्य किं भवति, चतुर्षु भागेषु विकल्पः भवत्येव। अतः यत्र चत्वारः इति भवति तत्र चत्वारः मध्ये क्लिक् कुर्वन्तु। यदि चत्वारः नास्ति, तत्र यदि द्विविधः अस्ति तर्हि द्विविधमध्ये एव क्लिक् कुर्वन्तु, उभयोरेव शुद्धं भवति। परवर्ती समये अस्ति NCERT इति संस्था कस्मिन् क्षेत्रे कार्यं करोति। NCERT संस्था कस्मिन् क्षेत्रे कार्यं करोति, राष्ट्रीय शिक्षा क्षेत्रे राष्ट्रीय शैक्षिक अनुसंधान प्रशिक्षण परिषद इति कार्यं करोति, राष्ट्रीय युवा शिक्षण क्षेत्रे अथवा राष्ट्रीय विश्वविद्यालय क्षेत्रे। विश्वविद्यालय क्षेत्रे किं भवति, UGC इति अस्ति। सम्यक् विकल्पः अत्र राष्ट्रीय शैक्षिक अनुसंधान प्रशिक्षण परिषद इति भवति। परवर्ती प्रश्नः अस्ति अधिवक्ता परीक्षा मौखिक परीक्षा नास्ति। न, अधिवक्ता परीक्षा मौखिक परीक्षा रूपेण न व्यवहारं भवति। तत्र शलाका परीक्षा, शास्त्रार्थ साक्षात्कारः, नीलपत्र निर्माणं। वास्तविकरूपेण अहमपि एतस्य उत्तरं कुत्रचित् अशुद्धम् उक्तम् इति चिन्तयामि। शलाका परीक्षा न भवति, शास्त्रार्थ अपि न भवति। अतः एतस्य किं भवति, ब्लू प्रिंट इति एतस्य एव मुख्यं भवति। अतः अधिवक्ता परीक्षा का भवति, ब्लू प्रिंट द्वारा, इत्युक्ते नीलपत्र निर्माणम्, इत्युक्ते नीलपत्र निर्माणद्वारा एव सम्भवति एव। परवर्ती प्रश्नः अस्ति विन्यास प्रेरण कौशलस्य अपर नाम अस्ति। विन्यास प्रेरणस्य अन्य नाम किम् अस्ति। प्रश्नोत्तर कौशलं, प्रस्तावना कौशलं, अन्वेषणं प्रधान कौशलं, श्यामपट्ट कौशलं। विन्यास प्रेरण कौशलस्य अपर नाम किम् अस्ति। व्यवहार कौशलम् इत्यस्य गुणस्य ग्रहणं कस्मात् विधेः भवति। पाठ्यपुस्तक, व्याकरणानुवाद, पाठशाला विदित, प्रत्यक्ष विदित। व्यवहार अत्र पश्यामः चेत् सम्यक् उत्तरम् अत्र किं भवति, व्यवहार कौशलम् इत्यस्य गुणस्य कस्मात् विधेः ग्रहणं भवति इति प्रत्यक्ष विदित। प्रत्यक्ष विदित एव स सम्यक् रूपेण व्यवहारं कथम् इत्यादि विषयस्य ज्ञानं प्राप्नोति एव। यथा एतत् स्पष्टं किञ्चित् करोमि, वयमपि व्यवहारे यदि भाषां व्यवहारं कुर्मः, अर्थात् संस्कृतभाषां पाठयामः, तत्र संस्कृतभाषा पाठनसमये एव किं कुर्मः, तत्र संस्कृतभाषायाः एव व्यवहारं कुर्मः। तस्मिन् समये किं भवति, यः छात्रः भवति सः अपि तस्य सम्यक् रूपेण ज्ञानं प्राप्नोति। अतः व्यावहारिककौशलम् इत्यस्य गुणस्य अन्य नाम किम् अस्ति, प्रत्यक्षविदित। प्रत्यक्षविदित एव सः किं करोति, सम्यक् रूपेण ज्ञानं प्राप्नोति एव। एतदपि तत्र समस्या कारणात् अहं तत्र उत्तरं न उक्तवान् आसम्। अत्र विन्यासप्रेरणकौशलस्य अपर नाम किम् अस्ति। अत्र विन्यासप्रेरणकौशलस्य अपर नाम भवति प्रस्तावनात्मककौशलम् इति। प्रस्तावनाकौशलमध्ये किं भवति, अत्र शिक्षकः किं करोति, छात्राणां मनसि तद् सम्यक् रूपेण उपस्थापयितुम् इच्छति, विषयः कः अस्ति इति। अतः विन्यासकौशलस्य अपर नाम किम् अस्ति, प्रस्तावनात्मककौशलम्। एतत् स्मरणे स्थापयन्तु एव। परवर्ती प्रश्नं प्रति गच्छामः। 23 प्रश्नः अस्ति प्रोफेसर BP वकील महोदयेन का विधि प्रतिपादयति। प्रत्यक्षविधि, व्याकरणविधि, पाठ्यपुस्तकविधि, व्याख्याविधि। पश्यामः चेत् प्रोफेसर BP वकील महोदयस्य विधिः आसीत् एव प्रत्यक्षपद्धतिः इति। प्रत्यक्षविधिः एव तस्य एव प्रमुखमेव आसीत् एव। परवर्ती समये अस्ति हर्वटीय पंचपद्धति इत्यस्य विधे विकसितं रूपं किम्। हर्वटीय पंचपद्धते विकसितं रूपम् अत्र किं भवति। विश्लेषणविधि, मूल्यांकनविधि, व्याकरणविधि, व्याख्याविधि। अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः किम् अस्ति नाम हर्वटीय पंचपद्धते विधे अन्य विकसितं रूपं भवति मूल्यांकनविधि इति। मूल्यांकनविधि भवति तस्य विकसितं रूपमेव। परवर्ती प्रश्नः अस्ति भाव अभिव्यक्तेः सर्वोत्तम साधनं किम् अस्ति।
स्वकीयभावं यदि वयं प्रकटयितुम् इच्छामः तदर्थं सर्वोत्तममाध्यमं किं भवति, साधनं किं भवति। अत्र सम्यक् विकल्पः किं भवति, भाव अभिव्यक्तिनिमित्तं सर्वोत्तमं साधनं भवति भाषा एव। भाषा एव भवति किम्, अस्माकं भाव अभिव्यक्तिनिमित्तं सर्वोत्तमं साधनमेव। परवर्ती प्रश्नः अस्ति, संस्कृतभाषया शिक्षणाय कौशलानां स्वाभाविकक्रमः विद्यते। भाषाकौशलानां स्वाभाविकक्रमः एतेषु कः अस्ति इति पृच्छति। श्रवणं, भाषणं, पठनं, लेखनं प्रथमेव अस्ति, अतः न अन्यत्र द्रष्टव्यम्। अत्र प्रथमविकल्पेव चयनं करणीयं। संस्कृतं यदा भाषां पाठयन्ति चेत् तत्र चत्वारः कौशलानि सन्ति, क्षम्यतां चत्वारि कौशलानि सन्ति। चत्वारि कौशलानि भवन्ति किं, श्रवणं, भाषणं, पठनं, लेखनम् इति। अद्य बहु समस्या भवति वीडियो निर्माणसमये, टेक्निकल् समस्या मध्ये मध्ये अपि कट् अपि भवति, तदपि मम ज्ञानमपि न भवति कथं किमर्थं भवति इति। संस्कृतशिक्षणस्य प्रयासः स्यात् सर्वदा ऊर्ध्वमुख, अधोमुख, अन्तर्मुख, निम्नमुख। अत्र सम्यक् विकल्पः भवन्तः वक्तुम् अर्हन्ति। संस्कृतशिक्षणस्य अस्माकं प्रयासः सर्वदा ऊर्ध्वमुख स्यात् एव। शिक्षया उद्देश्यम् ऊर्ध्वमुख भवेत् एव। परवर्ती प्रश्नः अस्ति, गुरो आदौ नियमपूर्वकपाठः, बोधज्ञानं, लब्धज्ञानम्, आदर्शवाचनम्, अनुवाचनम्। शिक्षकस्य नाम तत्र वाचनं भवति आदर्शवाचनं, परवर्ती समये आगच्छति अनुवाचनम्, अन्ते आगच्छति मौनवाचनम् इति। इत्युक्ते वाचनसम्पर्के प्रायः चतस्रः सन्ति, चत्वारि सोपानानि सन्ति। गद्यशिक्षणे सोपानत्रयम्, इत्युक्ते प्रारम्भिकसमये भवति आदर्शवाचनं, छात्रैः भवति अनुवाचनम्, अन्ते आगच्छति मौनवाचनम् इति। किन्तु एतदेव सम्यक् रूपेण कुत्र प्रचलति, सामान्यरूपेण पद्यशिक्षादाने किं भवति, प्रारम्भिकसमये शिक्षकः करोति सस्वरवाचनं, छात्रापि तत्रापि सस्वरवाचनमेव कुर्वन्ति। अनन्तरं मौनवाचनस्थाने सामूहिकवाचनं भवति। गद्यपद्यमध्ये एतदेव प्रभेदः भवति। एकवारं पुनश्च स्पष्टतां करोमि। गद्यसमये किं भवति, प्रारम्भिकसमये आदर्शवाचनम्, अनुवाचनं, मौनवाचनं। पद्यशिक्षादाने किं भवति, शिक्षकः करोति सस्वरवाचनम्, अनुवाचनं भवति, किन्तु मौनवाचनस्थाने किं भवति, सामूहिकवाचनं भवति। एतदेव तत्रैव प्रभेदः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रबन्धलेखः क्रियते। प्रबन्धलेखः कुत्र भवति, श्रुतलेख, अनुलेख, प्रतिलेख, रचनालेख। प्रबन्धलेखः मुख्यतः कुत्र चलिष्यति इत्युक्ते रचनालेखे एव चलिष्यति, अतः सम्यक् विकल्पः अत्र अस्ति रचनालेखः इति। अन्तिमप्रश्नः अस्ति, अक्षरस्य अनुकरणेन विहितः लेखः। अक्षराणाम् अनुकरणं कृत्वा यदा वयं लिखामः तादृशलेखः किम् इति उच्यते। तत्र उच्यते अनुलेखः इति। अक्षरस्य यदा वयम् अनुकरणं कृत्वा लिखामः तदेव किं भवति, सः लेखः भवति अनुलेखः इति। लेखस्यापि लेखनकौशलस्यापि सोपानचतुष्टयं भवति। यथा प्रारम्भिकसमये उक्तवान्, प्रारम्भिकसमये वर्ण, अक्षरः, शब्दः अथवा पदं, परवर्ती समये भवति वाक्यः, अनन्तरम् अनुच्छेदः। तथैव किं भवति अत्रापि किं भवति, प्रारम्भिकसमये अनुलेखः आगच्छति, परवर्ती समये प्रतिलेखः, परवर्ती समये श्रुतलेखः, परवर्ती समये रचनालेखः। एवं प्रकारेण लेखनकौशलस्य विकासार्थं वयम् एवं प्रकारेण पाठयितुं शक्नुमः एव। प्रारम्भिकसमये वर्णं पाठयति, परवर्ती समये पदम् आगच्छति, पदात् परं भवन्तः वाक्यं प्रति गच्छन्ति, वाक्यात् परम् अनुच्छेदं। तथैव तत्सर्वं कुत्र प्रचलति, अनुलेखे। प्रारम्भिकसमये अनुलेखे सः किं करोति, यथा उल्लिखितः अस्ति वर्णः तथैव अनुलेखे लिखति। प्रतिलेखे खातिकायां लिखति अथवा कृष्णफलकात् दृष्ट्वा लिखति, श्रुतलेखे श्रुत्वा लिखति। परम् अनन्तरं किं भवति, रचनालेखं मध्ये सः स्वयम् अनुच्छेदं वाक्यमेव लिखति एव। अतः सम्यक् विकल्पः अत्र किम् अस्ति, अक्षरस्य अनुकरणेन विहितः लेखः अनुलेख इति शुद्धम् उत्तरं भवति। मित्राणि, एतद् अद्यतनसत्रम् आसीत्। यद्यपि मध्ये मध्ये टेक्निकल् समस्या आसीत्, तत्रापि संशय नाम समाधानं कृत्वा एतावत्पर्यन्तं वयम् एतस्य सत्रस्य चर्चां कृतवन्तः। अग्रे मिलामः पुनश्च अग्रिमसत्रे रविवासरे पुनश्च मोक् टेस्ट् कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं, शुभरात्रि, धन्यवादः, नमस्कारः।